नमस्ते प्रिय प्रेक्षकाः अत्र मेल्पत्तूरु भट्टपादेन विरचितात् श्रीमन्नारायणीयात् विराडोत्पत्तिः इति चतुर्थदशकात् समृद्धः चतुर्थः श्लोकः अहमत्र पठामि। मायासन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्त्वां प्रतिबिम्बतो विविशिवान् जीवो वि नैवापरः कालादिप्रतिबोधिताध भवता संयोदिता च स्वयं मायासा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते। अथ श्लोकस्य पदच्छेदः मायासन्निहितः अप्रविष्टवपुषा साक्षी इति गीतः भवान् भेदैः त्वां प्रतिबिम्बतः विविशिकान् जीवः अपि न एव अपरः कालादिप्रतिबोधिता अथ भवता संयोजिता च स्वयं माया सा खलु बुद्धितत्त्वम् असृजत् यः असौ महान् उच्यते। अथ श्लोकस्य अस्य अन्वयः मायासन्निहितः अप्रविष्टवपुषा भवान् साक्षी इति गीतः तां भेदैः प्रतिबिम्बतः विविशिवान् भवान् एव जीवः अपि अपरः न एव। अथ कालादिप्रतिबोधिता भवता संयोजिता च सा माया खलु स्वयं बुद्धितत्त्वम् असृजत् यः असौ महान् उच्यते। अथ श्लोकस्य अस्य सारांशश्च यदि मायायां सान्निध्यमस्ति तथापि मायायाः अप्रवेशितस्वरूपवन्तं भवन्तं साक्षी इति च विशिनष्टि विविधरूपेषु प्रतिबिम्बितः माया भवति जीवात्मा एषः अपि भवान् च प्रलयात् परं काल अदृष्ट स्वभावप्रवृद्धिभिः उत्थापिते सति सा माया एव भवतः प्रेरणया स्वयं बुद्धितत्त्वं स्वीचकार यं महत्तत्त्वम् इति च कथ्यते। धन्यवादः।